गुरु दिव्यश्री शिवलिङ्गदासस्वाम रचित शारदाष्टकं हे शारदे शारदेसक्तजनानुकूले नागाधिपादिविबुधार्चितपादपत्नी लोके शरम्यमुखपङ्ग त्यवासे दासे सदा मयि दयां कुरु चारुशीले वेदात्मिके विमलपूर्णशशाङ्गवक्त्रे हारादिभूषणविभूषितसुन्दराङ्गी सन्तापहारिणि सुभाषिणि बोधरिणि दासे सदा मयि दयां कुरु चारुशीले हा हा सरस्वतिजगन्मयि नित्यशुद्धे वक्तुं भवच्चरिदमं बफणीश्वरोऽपि व्यक् तं न शक्त इति सम्यगहं स्मरामि दासे सदा मयि दयां कुरु चारुशीले हे दिव्यभारति कृपाम्बुनिधे कदाहं तत्पद्मनेत्रयुगलाभिमुखो भवामि भवामि यदि दुर्लभमत्र किं मे दासे सदा मयि दयां कुरु चारुशीले हे वाणि मद्हृदयपङ्कजपीठमध्ये वस्तुं सुखं जननि ते परमोत्सुकत्वम् यद्यस्ति जन्म जन्मसफलं ममः भवेत्वदासे सदा मयि दयां गुरुचारुशीले नारायणाख्यगुरुवर्यनिवासपूरि रम्ये महा निवासे स्तोत्रावलिश्रवणमोदसमस्तदि त्वद्दासे सदा महि दयां कुरु चारुशीले सर्वाश्रये विमलशुभ्रकुशेशयस्ति सम्पूर्ण चिन्तामणे सरसिजातिमनोज्ञपाणि दासे सदा मयि दयां कुरुचारुशीले सत्कर्मयुक्तजनदुःखविनाशनोल्के वाग्देवदे स्फटिगनिर्मलभासमानि सङ्गीतशुद्धमधुपानविनष्टसादि दासे सदा मयि दयां कुरु चारुशीले ॐ श्रीनारायणपरमगुरवी नमः